तदनन्तरं चित्तप्रवृत्ति अनुभवमेव भोगः इति तैः प्रतिपादितं। पृथिव्यादि कालोत्तर 30 तत्त्वानि सूक्ष्मदेहमिति 30 तत्त्वानि सूक्ष्मदेहमिति तैः उक्तं। भोगच्छेदनम् अनुभवरीत्या एव जायते इति तैः सम्यक्तया उक्तम्। एवमेव कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः एव अस्माभिः अनुभवः जायते इति लघुतया विस्तृततया सर्वेषां ज्ञातुं सरलरीत्या तैः उक्तम्। एवं नैयायिकघटनपूर्वकम् आत्मनि ज्ञानं वर्तते, तस्मादेव आत्मघटयोः परस्पर ज्ञानभेदं किं वर्तते इति तैः विस्तृतया उक्तम्। एवमेव सत्रेऽस्मिन् मम दृष्ट्या यत्किञ्चित् इदानीं वक्तव्यं। सम्पूर्ण संस्कृत शैवागम संगोष्ठी इति बीजावापनम् अस्माकं नाट्यसं कोटे महोदयः सुब्रह्मण्य उपाध्यायः बीजावापनम् इदानीं करोति। अस्माभिः अन्य क्षेत्रे एवमेव कार्यं करणीयम् इति जलरूपेण तद् बीजं वृक्षमपि वर्धनीयम् अस्माभिः। वर्धनाम् अभिवर्धता इति वचनेन न तु वृक्षः अटवी वनमपि अस्माकं समूहे एवमेव सम्पूर्ण संस्कृत संगोष्ठिः इतः परं प्रचलितव्यं। तत्सर्वं परमेश्वरस्य कृपया अवश्यम् अस्माभिः अनुष्ठीयमिति प्रार्थनापूर्वकं सत्रेऽस्मिन् मह्यमपि भागं दत्तवतेभ्यः अय्यामणिशिवाचार्य ट्रस्ट् वर्गेभ्यः सर्वेभ्यः अपि अन्येभ्यः सभायाम् अलङ्कृतवद्भ्यः वर्येभ्यः अन्येभ्यः श्रोतृभ्यश्च मम हार्दिक धन्यवादः। श्री अय्यामणि शिवाचार्य स्मारक धार्मिक दानशील संस्था निर्वाहकैः एते सम्मान्यन्ते। अधुना वेंकटेश्वर धन्यवाद भाषणेन द्वितीय सत्रं समाप्तिमेष्यति। तृतीय सत्रं तावत् द्वितीय घण्टायाम् आरभ्यते। सर्वेषामपि अत्र एका सूचना वर्तते। तत्र माध्याह्निकं सर्वमपि समाप्य द्वितीय घण्टायाम् अत्र सर्वेषामपि उपस्थितिः अनिवार्या इति सविनयं प्रार्थ्यते। अतः माध्याह्नः कालः अतीव श्रमकालः एव इति अहमपि अनुभवामि। अस्य सत्रस्य धन्यवादभाषणार्थम् आह्वयामि वेङ्कटेशं। तत्पूर्वं किञ्चित् विज्ञापनीयम् इति मम अभिप्रायः वर्तते। अस्मिन् सत्रे यैः भाषणं कृतं वर्तते तेषां भाषणम् अतीव रमणीयं भवति। सम्यक् एव तैः प्रतिपादितः विषयः वर्तते। पश्यन्तु, भोगविषये सम्यक् एतैः प्रतिपादितः। यदि भोगकारिका सम्यक् पठ्यते तर्हि तदा एव इतरेषां शास्त्राणां कथं खण्डनम् अस्माकं शैवज्ञैः कृतं वर्तते इति ज्ञानं पारयामः। यतः नैयायिकाः दूरीकृताः,
शब्दगुणगमाकाशम् शब्दत्वम् आकाशस्य एव लक्षणम् इति नैयायिकानाम् अभिप्रायः मतञ्च अघोरशिवाचार्यैः सप्रमाणं नैयायिकाः खण्डिताः नैव शब्दत्वं पञ्चभूतेषु अपि वर्तते पृथिव्याः अपि शब्दत्वं वर्तते अग्नेः अपि शब्दत्वं वर्तते वायोः अपि शब्दत्वं वर्तते कथं जलस्यापि शब्दत्वं वर्तते जलस्य झल झल इति शब्दः श्रूयते अग्नेः धम धम इति शब्दः एतत् सर्वं क्रियाक्रमद्योतिकायां प्रभाकारैः स्वीकृतं वर्तते एतत् सर्वः अपि विषयः भोगकारिकायां सम्यक् प्रतिपादितः अतएव यः भोगकारिकां पठति सः शैवागमः तावत् केवलं पूजापरः इति वक्तुं नार्हति केवलं शैवागमः नित्यनैमित्तिककाम्यपूजापरः एव इति वक्तुं न प्रभवति तद्वत् तत्त्वानाम् अस्माकं दृष्टिः ईदृशी स्यात् तत्त्वानां स्वीकरणेन को वा लाभः तत्त्वानाम् अस्वीकरणेन को वा दोषः एवं मायायाः स्वीकरणेन किमर्थं माया अङ्गीकर्तव्या किमर्थं माया न स्वीकर्तव्या इति भोगकारिका तत्र प्रथमश्लोकः सम्यक् प्रतिपादितः सम्यक् त्रिबन्धचित्कलायोग भोगविश्लेषमोक्षतम् एकस्य अस्य श्लोकस्य द्वितीयपादेन एव भोगः नामकः मोक्षः नामकः इति प्रतिपादितः बन्धेन बन्धितः चित् यदा कलाभिः साकं योगम् अनुभवति तस्य भोगः यदि भोगात् विश्लेषं प्राप्नोति तदा मोक्षः एकस्मिन्नेव श्लोके तत्रापि पादद्वयेन शैव सिद्धान्ते भोगः नामकः मोक्षः नामकः इति सम्यक् प्रतिपादितः तादृशमहत्त्वं वर्तते अस्माकं शैवागमग्रन्थानां महत्त्वपूर्णाः वयं परन्तु शैवागम ज्ञाननिष्ठ महत्त्वम् इतः परमपि ज्ञातुं प्रयासः अस्माभिः कार्यः यतः बहूनां शास्त्राणां खण्डनं बहूनां शास्त्राणां तिरस्कारः मतखण्डनम् इत्युक्ते मतनिष्ठविषयाः एव खण्ड्यन्ते न तु मतः किल अतः स्वपक्षस्थापनाय परपक्षखण्डनम् आवश्यकम् अनिवार्यं सुन्दरं च परन्तु स्वपक्षेन परपक्षाः खण्डिताः इत्युक्ते परमताः खण्डिताः इत्युक्ते तेषां वैशिष्ट्यं नास्ति इति वक्तुं नैव पारयामः अस्माकं दृष्ट्या तेषां पक्षाः खण्डिताः एव अत्सप्रमाणं खण्डिताः तादृश महत् वैशिष्ट्यं सुन्दरतया खण्डनं शास्त्र एतैः मोहमः उपाध्यायैः स्वीकृतः अयम् अंशः शास्त्रशब्दस्य निर्वचनं सम्यक् कृतम् इति अतः तादृशगुणः तादृशवैशिष्ट्यं वर्तते शैवागमानां तत् उद्धारणार्थमेव किञ्चित् प्रयासः विदुषां युष्माकम् आशिषा एव प्रयत्नः मया कृतः एव एतैः सभाध्यक्षैः उक्तवत् बीजावापनं परमेश्वरेण कृतं वयं सर्वे अस्माभिः जलसेचनमेव कर्तव्यमिति प्रार्थ्य द्वितीयसत्रस्य धन्यवादभाषणार्थम् आह्वयामि वेङ्कटेशं ततः पूर्वं तत्र शीर्गालिपाठशाला प्रांशुपालाः अत्र विराजन्ते एते महतां विदुषां तत्र पुत्रभूताः विराजन्ते तान् अहम् आह्वयामि तान् एते सम्मान्यन्ते तत्र संस्था निर्वाहकैः धन्यवाद।
एकदिन राष्ट्रीय सिद्धांत शैवागम संगोष्ठ्याः द्वितीय सत्रे सभाध्यक्ष पदवीं ऊढ्वा अस्माकं अनुगृहीतभ्यः आचार्यवर्येभ्यः व्याकरणशिरोमणि शैवागम कल्पद्रुम सोमशेखर महोदयेभ्यः प्रप्रथमं हार्दिकं धन्यवादान् ज्ञापयामि। एवं मुख्य अतिथिवर्येभ्यः कोटीश्वर शिवाचार्यवर्येभ्यः धन्यवादान् व्याहरामि। एवं अस्मिन् सत्रे स्वविषये स्वशीर्षके च स्वकौशल्यं स्ववाक्त्वं च सम्यक् प्रकटितवद्भ्यः काञ्चीपुरं कृष्णमूर्ति महोदयेभ्यः तिरुपुणवायिल् वेदारण्येश्वर महोदयेभ्यः इलुप्पूर् श्री जगदीश शिवाचार्येभ्यश्च हार्दिकं धन्यवादान् व्याहरामि। अस्याः संगोष्ठ्याः आयोजकाः सन्ति शिवागमवाचस्पति तिरुपति कार्तिकेय शिवाचार्य महोदयेभ्यः तेभ्यश्च कृते एवं अन्येभ्यः सर्वेभ्यः कृते च हार्दिकान् धन्यवादान् निवेदयामि। एवं अस्माकमपि अवकाशः दत्तवद्भ्यः अस्माकं मातृशः श्री नाटसिंहकोटै सुब्रह्मण्य महोदयेभ्यश्च विशिष्य हार्दिक धन्यवादान् व्याहरामि। धन्यवादाः। घण्टापर्यन्तं विरामः इति सर्वमपि माध्याह्ने सर्वं समाप्य झटिति सर्वैरपि आगन्तव्यमिति प्रार्थ्यते। श्री अत विरामः। तृतीयं सत्रमारभ्यते। सत्रस्य शिक्षादित्वेन आगताः विराजमानाः सन्ति। केचित् अलङ्कारशास्त्रेण विभूषिताः सन्ति, परन्तु अलङ्कारशास्त्रमेव यैः विभूषितं वर्तते ते अलङ्कारशास्त्रविभूषिताः अलङ्कारशास्त्र अध्यापकाः अत्यन्तसरलाः यते विराजन्ते अत्र उपस्थिताः। अस्माकम् आह्वानम् अङ्गीकृत्य झटिति अहम् आगच्छामि, चिन्ता मास्तु भोः, अहं निश्चयेन आगमिष्यामि इति उक्त्वा अत्र आगत्य सदसः अस्य सफलतां यते कुर्वन्तः सन्ति, अतः तान् अहं प्रार्थयामि स्वकीय आगमनेन वयं सर्वे पवित्रीभूताः, परन्तु तृतीयसत्रं तावत् पवित्रत्वेन विराजेत इति धिया अहम् आह्वयामि भवतः। अतः स्वकीय आगमनेन उपस्थित्या च सदा पवित्रीक्रियताम्, एवं वयं सर्वे पवित्रीक्रियन्ताम् इति प्रार्थ्यते। प्रवक्तारः विराजन्ते। सिद्धान्तशैवशास्त्रे मोक्षः इति अस्मिन् शीर्षके भाषितुम् उपस्थिताः पाण्डिचेरितः तिरुकुमरं शिवाचार्यवर्याः, तदनन्तरं सिद्धान्तशैवशास्त्रे शिवपूजास्तवः इत्यस्मिन् शीर्षके भाषितुं प्रवृत्ताः तिरुपरकुण्ड्रमतः पाठशालातः अध्यापकाः डॉक्टर श्री कार्तिकेय शिवाचार्याः, तदनन्तरं सिद्धान्तशैवशास्त्रे शिवज्ञानबोधसूत्रम् इत्यमुं शीर्षकम् अवलम्ब्य भाषितुम् उपस्थिताः विवेक भट्टर् इति विख्याताः, एते मधुरैतः।
तृतीयसत्रस्य स्वागतभाषणं कर्तुम् अहम् आह्वयामि वृद्धक्षेत्रात् आगतान् वृद्धकाशी इति विख्यातः वृद्धकाशी इति तस्य क्षेत्रम् अतः तस्मिन् क्षेत्रे एते विराजन्ते मित्रवर्याः एतेपि आलङ्कारिकाः अतः अस्य सत्रस्य प्रधानाध्यक्षाः मुख्यातिथयः आलङ्कारिकाः परन्तु किमुच्यते द्राविडभाषायां विद्वानेन विजानाति विद्वज्जनपरिश्रमम् इति सूक्तिः वर्तते अतः आलङ्कारिकपुरुषैः शोभितसभायाम् आलङ्कारिकाः एव आगच्छन्ति स्वागतभाषणं कर्तुं तान् वेदारण्येश्वरम् अहम् आह्वयामि एकदिन राष्ट्रीय सिद्धांत शैवागम संगोष्ठ्याः अस्याः अपराह्न सत्रस्य प्रथम संगोष्ठी इदानीम् आरब्धा वर्तते अस्य अपराह्नस्य द्वितीयसत्रस्य वक्तारः सन्ति पूर्वमेव प्रथम अपराह्नस्य प्रथम सत्रम् आरब्धं वर्तते तत्र एतस्मिन् प्रथमसत्रे चेन्नै अत्र पञ्चमलङ्कृतवत्यः ये मञ्चम् अलङ्कुर्वन्ति शिवागम वक्तारः सन्ति अत्र अस्य प्रथमसत्रस्य मुख्यातिथिरूपेण समागताः सन्ति चेन्नै भद्रपुरी संस्कृतकलाशालायाः साहित्य अध्यापकत्वेन विराजन्ते श्रीमन्तः उमापति महाभागाः अस्य सत्रस्य मुख्यातिथिरूपेण समागताः सन्ति तान् स्वागतोक्तिं उक्त्वा तेषां कृते स्वागतं व्याहरामि। अस्याः संगोष्ठ्याः अब्सर्वर् इत्युच्यते शिवागमवाचस्पतिः श्रीमन्तः कार्तिकेय शिवाचार्याः तिरुपतितः समागताः सन्ति एवं आयोजकाश्च अपि सन्ति एतान् महाभागान् मञ्चम् अलङ्कुर्वन्तु इति सम्प्रार्थये। यतः अस्य सत्रस्य नाम तिरुपति श्रीमन्तः चन्द्रशेखर शिवाचार्यः इति नाम्ना विराजते अस्य एतत् सत्रम् अतः तिरुपतितः एते महाभागाः आगताः अनन्तरं सिद्धान्तशैवशास्त्रे मोक्षः इति शीर्षकम् अवलम्ब्य भाषितुं समागताः सन्ति पाण्डिचेरीतः डॉक्टर के तिरुकुमर शिवाचार्य MA PhD एवं वक्तारः द्वितीयवक्तारः सन्ति सिद्धान्तशैवशास्त्रे शिवपूजास्तवः इति शीर्षकम् अवलम्ब्य भाषितुं समागताः सन्ति डॉक्टर श्री तिरुपरङ्कुण्डतः डॉक्टर श्री जी कार्तिकेय शिव महाभागाः एवं सिद्धान्तशैवशास्त्रे शिवज्ञानबोधसूत्रम् अवलम्ब्य भाषितुं समागताः सन्ति मधुरैतः शिवश्री एस् विवेकभट्टः MA निर्वाचकः एतान्
पुत्रीन् सर्वानपि त्रयाणाञ्च कृते स्वागतोक्तिम् उक्त्वा एतत् अस्य सत्रस्य आरम्भं कुर्वन्तु इति सभाध्यक्षान् सम्प्रार्थ्य विरम्यते। साक्षात् विषयं प्रति पुनः निवेदयामि। साक्षात् विषयं प्रति सर्वे वक्तारः आगच्छेयुः इति 15 निमेषाः 13 निमेषाभ्यन्तरे एका सूचना दीयते। तदनन्तरं 15 निमेषे तावत् अन्तिमघण्टारवः पाठ्यते। श्रीगुरुभ्यो नमः। सर्वेभ्यः नमस्कारः। सिद्धान्तशैवशास्त्रे मोक्षः इति श्रीरष्टमलकृते वयं पश्यामः। महत्त्वपूर्णा वर्तते इयं शैवपरम्परा। परम्परया शिवात् आगता विद्यते। अत्र शिवपरम्परा पदेऽस्मिन् शैवेत्यत्र वर्तमानशकारोऽत्र श्रूयमान तद्धितैकारेण शिवपरम्परयोः सम्बन्धः कश्चन परिवर्ति। कस्तावत् अयं सम्बन्धः इत्युक्ते जन्यजनकसम्बन्धः भवति। जन्या परम्परा, जनकः परमेश्वरेति राजते। एतादृशपरम्परायां समागताः गुरवः एव शैवागमानाम् एवं शैवसिद्धान्तस्य च परिपालकाः इति वर्ण्यन्ते। गुरवः एते शिवागमानां ज्ञानेन शैवसिद्धान्तमवगम्य तत्स्थापनाय बहून् ग्रन्थान् रचयामासु। शैवागमानां कृते एतेषां गुरूणां योगदानम् अनितरसाधारणं स्थानं स्वीकरोति। अतीते काले तदनन्तरं समायाताः गुरवः पूर्वाचार्यकृतग्रन्थज्ञानसाहाय्येन मकुटे रत्नवत् शैवसिद्धान्त अभिवर्धनाय एवं तत्प्रसारणाय च अनेकान् ग्रन्थान् अरचयत्। सत्सु बहुषु शैवसिद्धान्तप्रतिपाद्यमानेषु ग्रन्थेषु कारिकाद्वयमेतत् वितरां मुख्यस्थानमावहति विदुषां हर्षकञ्च। एवं शैवसिद्धान्तस्थापकग्रन्थेषु 8 प्रकरणेषु मोक्षकारिकेयं 7मं स्थानमेवं 8मं स्थानं परमोक्षनिराशकारिका च लभते। महत्वैशिष्ट्यं दरीदृश्यते अनयोः कारिकयोः। अत्र द्वयोरपि कारिकयोः एकैव कर्ता भवति। श्रीमद् उग्रज्योतिषिष्यः श्रीमान् सत्योज्योतिशिवाचार्यः। यथा कर्ता एकः तथा द्वयोरपि कारिकयोः वृत्तिः एकेनैव व्याख्यात्रा कृता विद्यते। सोऽयं श्रीमद्भट्टरामकण्ठेति भासते। न केवलं श्रीमत् सत्योज्योतिशिवाचार्यः कारिकाद्वयमेव अरचयत्, किन्तु शैवमतप्रकरणग्रन्थाः बहवः एतैः रचिताः विद्यन्ते। अत एव शैवागमसमयज्ञैः सदा आधारणीयत्वेन आदर्शरूपेण मन्यन्ते इति। एवमेव वृत्तिकारः श्रीमद्भट्टरामकण्ठः प्रकरणग्रन्थानां व्याख्यानं न केवलं चक्रे अपि तु उपागमानामपि वृत्तिं चकार। अत एतौ श्रीमत् सत्योज्योतिशिवाचार्यः श्रीमद्भट्टरामकण्ठश्च शैवपरम्परायाम् अप्रतिहत शोभारभरितौ विराजते। मोक्षकारिकायां परमोक्षनिराशकारिकायां च शैवसिद्धान्तमोक्षः सम्यक् वर्णितः निरूपितश्च वर्तते। स च मोक्षः चार्वाक वेदान्ति भाट्ट सांख्य पाशुपत कापालिक महभट्ट इत्यादीनां परमतानां मोक्षविषय समुल्लेखन पुरस्सरं खण्डनं कृत्वा मोक्षः साधितः वर्तते। पाशुपत निराकरणं वर्णयन्ति मोक्षं पाशुपताः इत्थं मुक्तिदशायाम् अणौ परमेश्वरनिष्ठ सार्वज्ञत्वादिगुणानां सङ्क्रमणमेति तद्यथा यथा कस्तूरिकामोदः पटादिषु तथात्मनि शिवस्य तद्गुणामुक्तौ सङ्क्रामन्ति तथा स्वयम् इति पाशुपतां मुक्तिं स्वकीयां परमां विदुः। एते पाशुपताः कस्तूरिपेटिकाज्ञायमवलम्ब्य स्वपक्षं स्थापयन्ति। यथा कस्तूरिकामोदः कालान्तरे पेटिकास्थ पटादिषु सङ्क्रामति तथा
तद्वत् भगवतः परमेश्वरस्य सर्वज्ञादिगुणाः आत्मनि यदा सङ्क्रामन्ति तदा मोक्षप्रसङ्गः एवं सङ्क्रान्तिद्वारैव शिवात्मनोः साम्यरूपमोक्षः सिद्ध्यति इति तेषां समयः। अत्रत्य सिद्धान्तशैवस्तु यद्येवं लक्षणं स्वीक्रियते तर्हि सङ्क्रमणस्य लक्षणं प्रथमं वक्तव्यं भवति। यदि सङ्क्रमणस्य स्वाश्रयपरित्यागेन आश्रयान्तरप्राप्तिः वा उत स्वाश्रयपरित्यागेन आश्रयान्तरप्राप्तिः वा लक्षणं। प्रथमलक्षणे स्वीकृते सङ्क्रमणस्य तादात्म्यसम्बन्धभङ्गप्रसङ्गः स्यादेव। सर्वज्ञत्वादयः गुणाः स्वगुणिनं विहाय अन्यत्र सङ्क्रमितुम् असमर्थाः भवन्ति। गुणगुणिनोः तादात्म्यसम्बन्धात् अत एवोक्तं मोक्षकारिकायां त्यक्त्वा स्वगुणिनं यान्ति न च गुणन्यन्तरं गुणाः गच्छतां च व्यवस्थेयं पदार्थानां विरुध्यते। पाशुपतपक्षे आक्षेपः अङ्गीकुर्मो वयमपि तादात्म्यसम्बन्धं गुणगुणिनोः परन्तु न केवलं वेदादौ अपि तु सिद्धान्तभूतशैवागमेष्वपि गुणसङ्क्रान्तिरपि इष्टादृष्टा च भवति। यथा स्वायम्भुवादौ अद्य सङ्क्रमितो योऽयम् अधिकारो मया त्वयि स कर्तव्यस्त्वया तावत् यावत् सङ्क्रमितो स्तः इति। तत्र आचार्यनिष्ठज्ञानं शिष्ये सङ्क्रामति इति ज्ञायते। श्रुतावपि निन्दना द्विजसाधूनां पापानामथ सेवनां पापं सङ्क्रमते पुंसां स्वपुण्यमपयाति च क्षमावत् अनुक्रोशात् पुण्यवद्भिः सहस्रितैः पुण्यं सङ्क्रमते पुंसां पापं याति तोऽन्यतः इति। अत्र पुण्यपापयोः सङ्क्रान्तिः उक्ता दृश्यते। अतः जीवे ईश्वर सर्वज्ञत्वादिगुण सङ्क्रान्तिः उचितैव। सिद्धान्तशैवः अपि एतन्नैव युज्यते वक्तुम् आचार्यनिष्ठ ज्ञानसङ्क्रान्तिः शिष्ये भवति इति विषयः न सङ्क्रान्तिविषयः अपि तु आचार्यवत् शिष्योऽपि व्याख्यानादिकं स्वातन्त्र्येण कुर्यादित्यर्थपरः। एवमेव पुण्यपापयोः सङ्क्रमणमिति अत्र तत्तत् जातीयविषयपरः एव न पुण्यपाकसङ्क्रमणपरः इत्यवधेयम्। अतः गुणिनं त्यक्त्वा गुणानां सङ्क्रान्तिः न युक्ता एव। एवं वर्तिनिष्ठदीपस्य अत्यन्तरे सङ्क्रान्तिः दृश्यते लोके इत्यापि न वाच्यं सङ्क्रान्त्युत्पत्त्योः भिन्नार्थकत्वात्। एवं तत्पक्षे स्वाश्रयपक्षत्यागे नेति लक्षणं वर्णितं भवति। परन्तु अत्र वर्तिषु दीपपूर्व आश्रयत्व अदर्शनात् वर्त्यन्तरे सङ्क्रमितं दीपतारतम्यसत्वात् एतल्लक्षणं न घटते। एवं कस्तूरिपेटिकाज्ञायेऽपि तत्र कस्तूरिकावयवानामेव पटादिषु अनुप्रवेशः ते न तथा कदापि श्वासापत्तिः कस्तूरिकायाः पटकसूक्ष्मरूप कस्तूरिकावयवोत्पत्ति स्वीकारात्। एवमेव औष्णजले वर्तमानवर्णिगतोष्णत्वस्य सङ्क्रान्तिरेव इति न युक्तम्। अत्रापि औष्णजले अनुद्भूतवर्णिगतोष्णत्वस्य सत्त्वात्। अतः पूर्वलक्षणमाश्रित्य सङ्क्रान्तिपक्षः यः साधितः तत् असाधुरेव। यतो हि परमेश्वरस्य स्वीकारे परमेश्वरे ज्ञानादिकं न स्यात् अन्यत्र सङ्क्रान्तत्वात्। एवं निरसंज्ञ ज्ञानस्य अंशमात्र सङ्क्रमणाभावात्। अतः प्रथमपक्षः नैव युक्तः। द्वितीयमपि लक्षणं स्यात् स्वाश्रयपरित्यागेनेति नैव युज्यते। तादात्म्यसम्बन्धभङ्गप्रसक्तेः एतत् सर्वं मनसि निधायैव मोक्षकारिकायां प्रतिपादितं विद्यते। तद्यथा विमोक्षे गुणसङ्क्रान्तौ ईशो ईश्वरतां प्रजयते गुणखण्डस्य सङ्क्रान्तौ गुणः सावयवो भवेत्। महाप्रतिपक्षविलासः तत्र महाप्रतिरस्तु मुक्तिदशायां मनोः
पूर्वमेव समुत्पद्यत इत्यतः उत्पत्तिसमतामोक्षः महाव्रतिभिरुच्यते इति एतन्नैव युज्येते यतोहि मोक्षकाले सार्वज्ञत्वादिगुणानाम् उत्पत्तिं यदि स्वीक्रियेत तर्हि सार्वज्ञत्वादिगुणानां नासप्रसङ्गः स्यात् एवमेव आत्मनः जन्यधर्माश्रयत्वाङ्गीकारे विकारित्वप्रसङ्गात् अनित्यत्वसिद्धेः तेन मोक्षात् सम्भवात् अनेनैव लक्षणेन चार्वाकमतः निरस्तः वर्तते चार्वाकस्तु आत्मनाशः वा आत्महानिः वा मोक्षः इति उपनयन्ति देहरूपात्मनः मुक्तिदशा बुध्यमानत्वेन एवम् अभावेन अपुरुषत्वात् एवं दुःखसाधनीयभूतहेतोः नष्टे प्राप्ते यथा दुःखनिवृत्तिः तद्वत् तस्यैव आत्मनः सुखसाधनत्वेन सुखस्यापि हानिप्रसङ्गेन अनुद्दिश्यत्वात् सांख्यपक्षनिरासः तत्र सांख्यकाः एवं ब्रुवन्ति प्रकृतिः तद्विकारोपाधानविषये पुरुषस्य रूप अवस्थानं कैवल्यमिति तत्र पुरुषः अचेतनः अतः पुरुषभोगाय महत् आदृष्टं कुरुते प्रकृतिः एवं पुरुषेण भोगः बुद्धिविवेकेन प्राप्यते पुरुषस्य विवेके समुत्पन्ने तथा अविवेककृतभोगस्य असम्भवः तेन प्रकृतौ महदादिकार्यनिष्पत्तेः तदुपाधानविरहेण अवस्थानरूपं कैवल्यमिति तेषां मतः सिद्धान्तशैवस्तु एवं न घटते वक्तुं यतः गुणतत्त्वोर्ध्ववादिना कर्मणा अभुक्तेन मोक्ष असम्भयति अनेन श्लोकेन अवगम्यते गुणतत्त्वोर्ध्वभोग्यस्य कर्मणोऽनुवर्तितः कैवल्यमिति साख्यानां नैव युक्तमसंशयात् इति तत्र आक्षेपः कश्चन ज्ञानाग्निः सर्वकर्माणि वस्पतः कुरुते जन इति वचनात् कथं कर्माणां युक्तत्वं सांख्यानां युज्यते एवं गुणपुरुषान्तरव्याधि मात्रफलं सांख्यानां तदुपरि कर्मक्षस्य कः प्रसङ्गः गुणनिवृत्त्या बुद्ध्यादिकरणानामपि विवृत्तेः एवं करणैः विना भोगस्य असम्भवात् इति तन्न न गुणप्रकृतिः आत्मनां करणसम्बन्धहेतुः अपि समत्वे सति कर्माणि तदुक्तं श्रीमत्स्वायम्भुवे कर्मतश्च शरीराणि विषयाः करणानि च इति एवं यदि संसारिकाः स्पृष्टं निरतिशयं सुखमेव मुक्तो इत्यङ्गीक्रियते तर्हि इच्छा स्यात् सकलभोगविरोधिरूपे कैवल्ये न कस्यापि इच्छा क्रियात् अतः कैवल्यं न पुरुषार्थः सांख्यानां वेदान्तिमतनिरासः अत्र वेदान्तवादिनः ब्रह्मलयात् ब्रह्मसमत्वेव मुक्तिः तन्मुक्तिः ब्रह्मसत्यं जगन्मिथ्या एकमेव द्वितीया इत्यादि साधनीभूतज्ञानेन प्राप्यते इति तन्न स्ववाक्यनिरोधः प्रसङ्गात् यतः एकमेवाद्वितीयम् इत्यङ्गीकारे साध्यं किं साधनं किम् इत्यादि प्रसङ्गः दीयात् यदि साध्यसाधनभावः तर्हि एतत्त्वं न सिद्धयेत् अतः बन्धयेत् मम माता इतिवत् भाति अतः एवं मोक्षकारिकायाम् एकत्वदर्शनं मुक्तेः साधनं स्वात्मबाधितं मोक्षमोचकर्तॄणां नाभेदे सा यतो भवेत् एवमेव शाक्तानामपि मोक्षविषयाः निरस्तः दृश्यते इत्यादीनि मोक्षविषयाणि बहवः सन्ति घण्टासंहारः यद्यपि मोक्षविषये चार्वाकादिपक्षाः सप्रमाणं निरस्ताः विद्यन्ते कीदृशः मोक्षः प्रकृतकारिकयोः प्रतिपादिता इति चेत् शिवसमानता एव मोक्षः अतः शिवसारूपो वा इति वर्णयामः अत एवोक्तं वर्तते अट्टप्रकरणान्तर्गत तत्त्वसङ्ग्रहे मूर्तिमधिष्ठाय हरः
पुरुषाणां पराहितैकदृक्शम्भुः कुरुते तु मुक्तिः वृद्धबलत्वात् स्वतो असमर्थानां विद्येशत्वं च अपरमुक्तिः परेह शिवसमता इति तादृशमोक्षप्राप्तये दीक्षैवालं विना दीक्षा मोक्षः नैव सिद्ध्यति मनोः तदेव प्रतिपादितं भवति मोक्षकारिकायां मलादिपाशविच्छित्तिः सर्वज्ञानक्रियोद्भवः मोक्षस्तत्कारणं शम्भुः स्वशक्तिः करणं प्रभोः पश्वात्मा मोच्यमानत्वात् कर्मकारकमिष्यते नित्यमुक्ततया कर्तुं मोक्षाख्या कर्मकाकृतिः इति अतः शिवसाम्यरूप एव मोक्षः तत्करणं विद्यते दीक्षाज्ञं कर्मेति सिद्धान्तशैवानां प्राधान्यतः। धन्यवादः। शीर्षकं तावत् सिद्धान्तशैवशास्त्रे शिवपूजास्तवः इति विद्यते। तत्र सिद्धान्तशास्त्रं किम् इति वयं सर्वेपि जानीमः एव, यतः सभा इयं सिद्धान्तशास्त्रम् अधिकृत्य एव प्रवर्तते। अतः इदानीं शिवपूजास्तवम् अधिकृत्य यथामति वक्तुकामोऽस्मि। शिवपूजास्तवः इति एकः ग्रन्थः उच्यते। स्तवस्यास्य रचयिता श्री ज्ञानशम्भु आचार्यः। नाम्नि शिवपूजास्तव इति पदत्रयं विद्यते। तत्र शिवशब्देन परशिवः उक्तः, पूजा नाम सपर्या इत्यर्थः, स्तवः नाम स्तोत्रम् इति। शिवस्तवः इत्युक्ते शिवं प्रति कृतं स्तोत्रम् इति ज्ञातुं शक्यते। परन्तु ग्रन्थस्य नाम तावत् शिवपूजास्तवः इति विद्यते। शिवपूजायाः स्तवः शिवपूजास्तवः इति वक्तुं शक्यते वा इत्युक्ते तत् न सङ्गच्छति। यतः स्तवशब्दस्य गुणनिष्ठगुणाभिधानं स्तवः इति लक्षणम्। अनेकगुणभूषितस्य ईश्वरस्य अथवा पुरुषस्य गुणवर्णनम् एव स्तवः स्तोत्रम् इति। समस्तकल्याणगुणगणविभूषितः शिवः गुणी तन्निष्ठस्य गुणवर्णनम् अभिधानं स्तवः इति उच्यते। परन्तु शिवपूजा तावत् एका क्रिया साक्षात् स्तोतुं न शक्या। अतः शिवपूजा स्तवः इत्युक्ते स्तवः एव पूजारूपः पूजास्तवः नाम स्तोत्रात्मकं शिवपूजनम् इति ज्ञातव्यम्। स्तवः एषः शिवपूजाक्रमविवरणरूपेण शिवं स्तौति इति अवगन्तव्यः। ग्रन्थस्यास्य अद्भुतं व्याख्यानं विद्यते, परन्तु व्याख्यातृ नाम न ज्ञायते। बहुभिः आचार्यैः तत्र प्रशंसितो विद्यते ग्रन्थकारः एवं व्याख्यातारश्च। ग्रन्थाचार्यः श्रीमज्ञानशिवाचार्यः श्रीमद्गोळकमठनिवासी। सः स्वसन्तानागमभूत वार्तुलभेदविशतिकालोत्तराद्यर्थं विविच्य ज्ञानरत्नावली नाम्नी 7,000 एकां पद्धतिं कृतवान्। ततः प्रमाणश्लोकैः अनेकैः निर्णीतां तां पद्धतिम् अनुसृत्य नित्यानुष्ठानवासनां पूजास्तवव्याजेन समुच्चिनोति इति व्याख्याकारैः उक्तमस्ति। ग्रन्थकारः चोळदेशीयः इति ग्रन्थस्य अन्तिमश्लोकेन ज्ञायते। ग्रन्थकर्तुः कालविषये विदुषाम् अभिप्रायः एवं विद्यते यत् तस्य कालः सामान्ययुगं 12 शताब्दम् इति। कारणम् एवं ऊह्यते। श्रीमत्त्रिलोचनशिवाचार्यः श्रीमत् अघोरशिवाचार्यं तथा श्रीमद्ज्ञानशिवाचार्यं च आचार्यत्वेन स्तौति। अतः श्रीमद् अघोरशिवाचार्यस्य समकालीनः अयं श्रीमद्ज्ञानशिवाचार्यः इति अनुमीयते। अष्टमश्लोकव्याख्यानावसरे एवमेव अस्मत्पितामहेन सिद्धान्तसारावलीकृता त्रिलोचनशिवेन इति युक्तत्वात् व्याख्यातुः कालः 13 शताब्दस्य अन्ते अथवा 14 शताब्दस्य आरम्भे वा भवितुमर्हति। ग्रन्थः तावत् प्रातरित्यादि विप्रोत्तुङ्ग इत्यर्थैः नानावृत्तैः 7
ग्रन्थः शिवदीक्षया दीक्षितस्य कर्तव्यभूतायाः आत्मार्थपूजायाः सिंहावलोकनम् इव रचितः भवति। एवं पूजान्तर्गतानां तत्त्वानाम् अपि तत्र तत्र विवरणं क्रियते। प्रथमे श्लोके प्रातरुत्थानप्रभृति शिवपूजान्तं कर्तव्यानां क्रियाणां नामानि निर्दिश्यन्ते। ग्रन्थाभ्यन्तरे विद्यमानानां विषयाणाम् अनुक्रमणीय प्रथमश्लोकः विद्यते इति वक्तुं पारयामः। तत्र यः पुरुषः लब्धदीक्षः सन् प्रातः मध्याह्नसायाह्न अर्धरात्रेषु क्रमेण वारुण मन्त्र मानसस्नानपूर्वकं मार्जनाद्यङ्गोपेतं कालोपाधिवशात् भिन्नाम् एकां शिवशक्तिं सन्ध्यां तत्प्रभामण्डलमध्यस्थितः अर्थात् सन्ध्यातः शिवं ध्यायेत्। एवं द्वारपालार्चन यागधामगत विघ्नोद्वासनादिः प्रभोः परमेश्वरस्य पूजां नित्यं करोति। तस्य भोगमोक्षाख्यं सिद्धिद्वयमपि भवति इत्युक्तम्। द्वितीये श्लोके एकस्याः ईश्वरशक्तेः उपाधिभेदवशात् अनेकत्वं भवति। एवं प्रातर्मध्याह्नसाय अर्धरात्रादिकालोपाधिवशादेव तस्याः शिवशक्तेः ब्राह्म्यादिरूपत्वं सिद्धम् इति निरूपणं क्रियते। तृतीयश्लोकादारभ्य षष्ठश्लोकपर्यन्तं प्रातः मध्याह्न सायाह्न अर्धयामकालेषु शैवसन्ध्यावन्दनसमये कर्तव्यं सन्ध्यात्मकशिवध्यानम् उच्यते। तत्र व्याख्याने कालं प्रति उच्चार्यमाणानां प्रासादमन्त्राणां भेदः अपि उक्तः। सप्तमे श्लोके देहशुद्ध्यर्थं कर्तव्यः जीवरक्षणप्रकारः वर्णितः। अष्टमे श्लोके प्राणायामद्वारा अनुष्ठीयमाणां पञ्चभूतात्मकस्य देहस्य शुद्धिं निरूप्य भूतशुद्ध्यन्तर्यतेन हवनसमाधिसमाहारात्मिकाम् आत्मशुद्धिं यः प्रत्यहं प्रातस्सायं कुरुते सः शैवं पदं याति इति वर्ण्यते। नवमे श्लोके अन्तर्यागं वक्तुकामः हृदये कर्तव्यायाः अर्चायाः आधारभूतं लिङ्गनिश्चयं निरूपयति। तत्र शिवः अणोः अणीयान् महतो महीयान् अपि तु सः सर्वेषामपि जीवानां शरीरेषु अन्तर्यामित्वेन विराजते इति ज्ञातव्यम्। एवं सः परमेश्वरः शिवलिङ्गमध्ये पूज्यः इति च उक्तम्। दशम एकादश द्वादश श्लोकेषु अन्तर्यजन हवन ध्यानलक्षणं च विस्तरतः प्रोक्तम्। त्रयोदशे श्लोके सिद्धान्तमार्गस्थितसाधकानां शैवसिद्धान्तमार्गस्थितानां परमेश्वरस्य पूजनम् आत्मस्थान द्रव्य मन्त्र लिङ्गशुद्ध्यात्मक पञ्चशुद्धिक्रमेणैव भवितव्यं विलोमतः मास्तु इति भगवन्तं प्रार्थयति। चतुर्दशे श्लोके आधारशक्तिः पद्मगन्धान्विता अस्ति। अनन्तासनं सहस्रपत्रपद्मरूपं भवति। सिंहासनं शिवासनधारिणां धर्मज्ञानवैराग्य ऐश्वर्य अधर्म अज्ञान अवैराग्य ऐश्वर्यरूपाणां स्थानं भवति। योगासनं अधश्चतरूपं भवति। पद्मासनं दलकेसरकर्णिकान्वितनवशक्तिविशिष्टं भवति। विमलासनं सूर्यचन्द्राग्निशक्तिमण्डलसङ्घं भवति। एवं रूपेण विराजमानस्य शिवासनस्य पञ्चासनस्य प्रणामः क्रियते। पञ्चदश षोडश श्लोकयोः शिवासनभूतस्य पद्मस्य अर्थरूपः पृथिव्यादिक्रमः एवं अवयवरूपः गन्धादिक्रमश्च निरूप्य तत्र स्थितस्य शिवमूर्तेः प्रणामश्च उक्तः। सप्तदशे शिवासनस्य अर्थरूपस्य पृथिव्यादेः एवं शिवमूर्तेः योजनाप्रमाणेन व्याप्तिवर्णनं क्रियते। अष्टादश एकोनविंश श्लोकेषु शिवदेहस्य विद्यादेहत्वं वर्णयन्ति आचार्याः। एकविंशे द्वाविंशे च स्फटिकरूपस्य अर्थात् स्वच्छस्य शिवस्य पञ्चमुखानां रक्तकृष्णादिवर्णभेदकारणं किम् इति वर्णयति। यथा ईशानं मुखं वास्तविकं स्फटिकाभं विद्यते। तत्पुरुषं मुखं पूर्वदिक्पालकस्य इन्द्रस्य छायया ऐरावतगजारूढं स्वर्णवर्णं विद्युतस्य ध्यानं
इन्द्रस्य छायया स्वर्णवर्णत्वेन भाति अघोरं मुखं दक्षिणस्थस्य यमस्य छायया कृष्णवर्णत्वेन विराजते वामदेवं मुखं उत्तरस्थस्य कुबेरस्य छायया रक्ताभमिव भवति एवं सद्योजातं मुखं पश्चिमस्थस्य वरुणस्य छायया सुश्वेतत्वेन विराजते अमुमेव विषयं मनसि निधाय माणिक्यवाचकस्वामिनः शिवपुराणे निरङ्गल्लोर ऐन्द्रया इति भगवन्तं प्रशंसन्ति त्रयोविंशे आदिभौतिकदेह अध्यात्म अनुसदाशिवस्य ईशानादीनां मुखानां बालयौवनवृद्धस्त्रीनराकारत्वं तत्त्वतः भवति सिद्धान्तशैवशास्त्रे शिव सदाशिव रुद्रादीनां नामनिर्देशानन्तरं तेषां शब्दानां वाच्यम् अनुपक्षस्थं वा उत शम्भुपक्षस्थम् अथवा शक्तिपक्षस्थं वा इति समालोच्य निर्णेतव्यम् चतुर्विंशे अणुसदाशिवहस्तगतानां दशानाम् आयुधानां नामानि निर्दिश्यन्ते पञ्चविंशे आदिदैविक अधिष्ठातृशिवस्य आयुधानां सहजशक्तिविलासताम् अभिदधाति षड्विंशतितः 30पर्यन्तैः ईशानादीनाम् 38 कलानां स्वरूपं तत्त्वार्थं च विशदीक्रियते 31 आवाहनप्रकारं वक्तुम् आरभमाणः प्रथमं प्रासादमन्त्रगतं द्वादशान्तस्थितं शिवं प्रणमति 32 प्रासादमन्त्रस्थ अकारादिकलानां मात्रार्थनपूर्वं समनाकरात्मक आसनविशिष्टं निष्कलशिवं नमस्करोति 33 अकारादि उन्मनान्तानां षोडशानां कलानाम् उपरि विद्यमानं निष्कलरूपः शिवः अस्मान् रक्षतु इति प्रार्थयति 34 मन्त्रपतित्वेन विराजमानस्य प्रासादमन्त्रस्य लक्षणवर्णपूर्वकं नमस्कारं करोति 35 आवाहनस्थापनसन्निधानसनिरोधनादि मुद्राभिः हृदयादिमन्त्रन्यासैः वाद्याचमनाद्य पुष्पदानादिभ्यश्च कृतं तव पूजनम् एव जन्मसाफल्यम् इति शिवपूजायाः महिमानम् उद्घोषयति आवाहनस्थापनसन्निधानं निरोधनाकुण्ठनभेदमुद्राः आवाहनादीनां तात्पर्यम् एवं विवृणोति आवाहनं नाम स्वात्मनि चित्प्रकाशहेतुकम् स्थापनं नाम यावत् पूजा तावत् अभिमुखं स्थापनम् सान्निध्यम् आत्मनः ईश्वरस्य सन्निधानम् अभिमुखजातं प्रासादपरम्पराभिसन्निधानम् अत्र आभिमुख्यं नाम पूज्यपूजकयोः आभिमुख्यश्रुत्या तयोः कस्य सान्निध्यम् आभिमुख्यम् इत्याकाङ्क्षायाः निरासाय मुखनिर्णयः कथ्यते अतः आभिमुख्यं नाम तत्र सत्यानने मन्त्री स भवेत् सौम्यमानसः सौम्यचित्तः प्रसन्नात्मा भवेत् सौम्यक्रियामः इत्येव इति व्याख्यातवचनं संरोधनं नाम आकर्मकाण्डपर्यन्तं शिवे विशेषसन्निधिः यः निरोधः अपरिक्षयः इति व्याख्यानं 37 च हृदयादीनां तत्त्वविमर्शः क्रियते 41 स्वभावशुद्धस्य शिवस्य वाद्य आचमन अध्यादीनां दानम् एवं पुष्पसमर्पणम् इत्यादिकम् आत्मविशुद्धिहेतुकं शिवपदप्राप्तिहेतुकं च इति सूचयति 40 उपचाराणां स्नानादीनां विवरणं स्नानं स्वात्ममलापं गन्धलेपनं वस्त्रसमर्पणम् आभरणसमर्पणं पुष्पमालादिभिः अलङ्करणम् इत्यादिकम् अणोः जीवस्य शुद्धभुवनभोगार्थमेव एवं दीपाराधनं तु शिवज्ञानदम् इति च उपचाराणां तात्पर्यं वर्णयति 41 शिवाङ्गसम्भवानाम् अष्टदिक्स्थितानां हृदयादीनां मुतिः क्रियते 42 भोगाङ्गपूजनम् आत्मनः शिवगुणप्राप्त्यर्थम् ऐक्यं शुद्धात्मनः अर्चकस्य एकीभावनाय नित्यतृप्तस्य शिवस्य अन्ननिवेदनादिकं मनस्तृप्त्यर्थमेव एवं तव शिव अर्चाफलं शिव
विषये ग्रन्थकर्ता ज्ञानशम्भुः विप्रोत्तुङ्गः चोळदेशीयः सिद्धान्तशास्त्रज्ञः आत्मनां भोगमोक्षाय पवित्रमेतत् शिवपूजास्तोत्रं शिवागमोक्तप्रकारेण कृतवान् इति उक्त्वा समापयति। अस्यां सभायां पत्रं प्रस्तोतुम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः मम हार्दिकान् नमस्कारान् निवेद्य विरमामि। श्रीगुरुभ्यो नमः। नमस्सभायै सभापतिभ्यश्च मम गुरून् आचार्यान् एवं सभायाम् अस्यां नायकत्वेन विराजमानान् विद्वत्कल्लजान् सर्वान् नमस्कृत्य दत्तमस्ति सिद्धान्तशैवशास्त्रे शिवज्ञानबोधः इति शीर्षकम् अवलम्ब्य यथामति वक्तुं प्रारभे। ग्रन्थस्य नाम शिवज्ञानबोधः इति विद्यते। तत्र शिव ज्ञानं बोधः इति पदत्रयं वर्तते। शिवः इति पदेन अत्र परशिवः उक्तः। तस्य शिवस्य ज्ञानं शिवज्ञानमिति। बोधशब्दस्यापि ज्ञानमित्येव अर्थः भवति। एवञ्चेत् शिवज्ञानबोधः इति न सङ्गच्छते। अत्र अस्माकं पूर्वाचार्यैः एवं व्याख्यातं बोधः नाम उपदेशः इति। अर्थात् शिवस्य ज्ञानं शिवज्ञानं तस्य उपदेशः बोधः इति अवगन्तव्यः। ग्रन्थस्य परिचयः एवं विद्यते। सिद्धान्तशैवशास्त्रे शिवज्ञानबोधः मुख्यं स्थानम् आवहति। एषः ग्रन्थः 12 सूत्रात्मकः। सूत्राणि एकानि श्रीमद्गौरवागम पाशविमोचनपटलान्तर्गतानि, अपि तु पृथक्तया शास्त्रत्वेन अङ्गीकृतः विद्यते। अतः अस्य शिवज्ञानबोधग्रन्थस्य अथवा शिवज्ञानबोधशास्त्रस्य व्याख्याः बहुभिः महद्भिः कृताः। तत्र इदानीं श्रीमान् सदाशिवशिवाचार्यविरचिता सिद्धान्तसूत्रवृत्तिः, श्रीमान् शिवाग्रयोगिशिवाचार्यविरचिता बृहट्टीका, संग्रहभाष्यं, लघुटीका, श्रीमान् निगमज्ञानदेशिकविरचितः शिवज्ञानबोध उपन्यासः, श्रीमान् शालिवाटी ज्ञानप्रकाशाचार्यविरचिता वृत्तिश्च लभ्यन्ते। पूर्वोक्तानां व्याख्यानां मध्ये श्रीमान् सदाशिवशिवाचार्यविरचिता वृत्तिः एव प्राचीनतमा मया स्वीकृता च। व्याख्याता तु सदाशिवशिवाचार्यः। सः तु वेदशिवागमपारङ्गतः वैदिकशैवसिद्धान्तप्रतिष्ठापकः आसीत्। अयं वामदेव ऋषेः सम्प्रदायप्रवर्तकः। मणिकर्णिका नाम्नि मठे निवसन् शैवसन्न्यासी च आसीत्। एषः विश्वेश्वरशिवाचार्यस्य प्रधानशिष्यः आसीत्। ग्रन्थस्यास्य उपदेशपरम्परा एवं विद्यते। मेरुपर्वतस्य कैलासनामकशिखरे विराजमानं भगवन्तं दक्षिणामुखी नन्दिकेश्वरः ज्ञानपादम् उपदेष्टुं पृच्छति। तेन मुदितः सन्तुष्टः स एवम् उपदिशति। अर्थानां सृष्टेः पूर्वं सर्वमपि ज्ञानम् अतिसूक्ष्मरूपेण ज्ञानस्वरूपे निष्कलपरशिवे आसीत्। स च परशिवः तज्ज्ञानं सकलनिष्कलस्वरूपाय सदाशिवाय उपादिशत्। स च सदाशिवः तज्ज्ञानं वाग्रूपेण कामिकादि 98 निर्माय स्वस्य पञ्चभिः वक्त्रैः प्रणवादिभ्यः उपदिष्टवान्। तदा उपदेशकाले प्रणवादिभिः सह रुरुनामक कश्चन उपश्रोता अपि आसीत्। स च रुरुः सर्वमपि ज्ञानमार्गं सङ्ग्रहेण मह्यम् उपदिश इति सदाशिवं पप्रच्छ। गुरोः अनुग्रहार्थं सकलेभ्यः आगमेभ्यः सारं समुद्धृत्य अनुष्टुप् छन्दसा 12 सूत्रात्मकं शास्त्रं सदाशिवः प्रणीतवान्। तस्य शिवज्ञानबोधः इति नाम। सदाशिवश्च तेन शिवज्ञानबोधेन सहितं सर्वमपि आगमशास्त्रम् अनन्तेश्वराय उपादिशत्। अस्य च उपदेशस्य महौघक्रमः इति नाम।
अनन्तेश्वरश्च सर्वं यथाश्रुतं दक्षिणामूर्तये मह्यम् उपदिदेश। अहमपि ज्ञानपादस्य उपदेशार्थं शिवज्ञानबोधाख्यं तदेव सिद्धान्तसूत्रजालं तस्य अर्थं च तुभ्यम् उपदिशामि। त्वमपि भक्तेभ्यः आत्मभ्यः इदं शास्त्रम् उपदिश इति दक्षिणामूर्तिः नन्दिकेश्वरम् उवाच। इदानीं व्याख्याविषये पश्यामः। शिवज्ञानबोधशास्त्रे 12 सूत्राणि सन्ति। तत्र प्रथमसूत्रे द्वितीयसूत्रे च जगतः कर्तृसत्ये प्रमाणं किं, कर्तुः लक्षणं किं, विद्यमानस्य जगतः संहारः ततः सृष्टिश्च कथं भवति, मायामनस्य कर्ममनस्य च सत्त्वे प्रमाणं किं, लक्षणं किम् इति एते विषयाः व्याख्याताः। ततः पशोः अस्तित्वे पशुत्वस्य अस्तित्वे च प्रमाणं किं, लक्षणं किम्, ईश्वरः तिरोधानकृत्यं कथं करोति इति एते विषयाः तृतीयसूत्रे चतुर्थसूत्रे च व्याख्यायां चर्चिताः। ततश्च पशूनाम् अन्तर्यामित्वेन पशुपतिः अस्ति, स एव पशूनां पालकः इति एते अंशाः पञ्चमसूत्रे व्याख्यायाम् उपन्यस्ताः। सप्तमे च सूत्रे सत् नाम किम्, असत् नाम किम् इति निरूपितम्। अनन्तरं शिवस्य अनुग्रहादेव श्रवणं, मननं, निधिध्यासनं, मोक्षः इत्येते क्रमेण फलन्ति इति अष्टमनवमसूत्रयोः विवृतम्। ततः पाशनाशानन्तरमपि पाशवासनायाः क्षयः शिवानुग्रहादेव सम्भवेत्। सञ्चितकर्मणां नाशानन्तरमपि आगमिककर्मणां सम्बन्धाभावः अपि शिवानुग्रहादेव भवेत्। शिवानुग्रहप्राप्त्यर्थं प्रपत्तिः कर्तव्या इति एते विषयाः दशमसूत्रे प्रतिपादिताः। एवम् एकादशसूत्रे 12सूत्रे च अन्तरङ्गभक्तिः, बहिरङ्गभक्तिः, एतत् भक्तिद्वयसम्बन्धी योगक्रमः, क्रियाक्रमः, चर्याक्रमः इति एते विषयाः संस्थापिताः। एवं रीत्या शिवज्ञानबोधसूत्रेषु सिद्धान्तसूत्रवृत्तौ च पतिपशुपाशनामकाः त्रयपदार्थाः ज्ञानक्रियायोगचर्याख्याः चतुष्पादविषयाश्च निरूपिताः। अस्य शास्त्रस्य अनुबन्धचतुष्टयम् एवं विद्यते। पतिपशुपाशविवेको विषयः, पाशपरित्यागेन अखण्डाकारसच्चिदानन्द अद्वयपरिपूर्णशिवसायुज्यरूपमुक्तिः प्रयोजनं, शक्तिपातवन्तः अधिकारिणः आत्मनां शिवज्ञानेन शिवानन्य अनुभवबोधः सम्बन्धः इति। इदानीं शिवज्ञानबोधे पतिः इति विषये पश्यामः। शैवसिद्धान्ते त्रयः एव पदार्थाः पति, पशु, पाशाः। अत्र शिवज्ञानबोधे प्रथमद्वितीयसूत्राभ्यां त्रिपदार्थेषु मुख्यभूतः पतिपदार्थः निरूप्यते। पत्युः निरूपणं तथा तस्य कर्माणि च प्रतिपाद्यन्ते अयं सूत्रात्। स्त्रीपुंनपुंसकादित्वात् जगतः कार्यदर्शनात् अस्ति कर्ता सहृद्वैतत् सृजत्यस्मात् प्रभुर्हरः अन्यः सन् व्याप्तितोऽनन्यः कर्ता कर्मानुसारतः करोति संसृतिं पुंसा आज्ञया समवेतया। जगत् सावयवं दृश्यते, अतः जगत् कार्यमेव। तेन जगतः कर्ता कश्चित् भवेदेव इति विचार्यते। जगतः सावयवत्वात् जगत् सकर्तृकमेव स्यात् इति सावयवत्वं हेतुः उच्यते। उक्तं च पुष्करे विवादाध्यसितं विश्वं विश्ववित् कर्तृपूर्वकं कार्यत्वादावयोः सिद्धं कार्यं कुम्भादिकं यथा। वस्तुतः अस्माभिः दृश्यमानम् इदं विश्वम् ओतप्रोतरूपम् अवयवशिष्टं दरीदृश्यते। अतः यद्यत् सावयवं तत्तत् सकर्तृकमिति व्याप्तिं प्रदर्श्य अस्य विश्वस्य अवश्यं कश्चित् कर्तृरूपेण विद्यते एव इति प्रतिपादनीयम् अस्ति। यथा वा घटं कपालात् यवयवशिष्टं दृष्ट्वा अयं घटः सकर्तृकः इति निश्चित्य तस्य कर्ता कश्चित् कुलालः इति वदामः।
कर्ता हरः इति वदिष्यामः। तत्र अयं पूर्वपक्षः अनुमानं तु सपक्षं दृष्ट्वैव साध्यते। यथा वा पूर्वं कुलालेन क्रियमाणं घटं वीक्ष्य तदनन्तरम् अन्यं घटं दृष्ट्वा घटोऽयं कुलालेन निर्मितः इति अनुमिनुमः। परं केनचित् कर्त्रा सृज्यमानं जगत् पूर्वं दृष्ट्वा खलु जगदिदं सकर्तृकम् इति अनुमानं शक्यते इति प्रश्नः। अस्य समाधानं तु अनुमाने प्रकारद्वयं विद्यते। यत् विशिष्टदृष्टं सामान्यदृष्टमिति। तत्र विशिष्टदृष्टे अनुमाने घटात् कुलालस्य अनुमानं क्रियते। सामान्यदृष्टे धर्मं दृष्ट्वा धर्मी अनुमीयते। यथा वा पिशाचग्रस्तानां चेष्टाः वीक्ष्यैव मनुष्याः पिशाचग्रस्ताः इति। तदेव जगतः सावयवत्वं धर्मं वीक्ष्य जगदिदं सकर्तृकमेव इति अनुमानं सिद्ध्यति। तदुक्तं किरणे। दृष्टं सामान्यतो दृष्टमिति तत् साधनं द्विधा। तत्राद्यपक्षयोग्यस्य पदार्थस्यानुमानकम् अन्यस्ततोऽप्यदृष्टस्य पदार्थस्यानुमानकं। तथैव पशवः केचित् ग्रहग्रस्तानि पूर्वते विकारास्तत्र दृश्यन्ते ग्रहः क्वापि न दृश्यते इत्येवं रूपेण पतिः अनुमानेन साध्यते। सपतिः जगतः कर्ता अर्थात् निमित्तकारणम् उपादानकारणं तु बिन्दु माया इति बहुधा उच्यते। अत्र अयं संशयः। पतिः एव सर्वश्रेष्ठः तर्हि तेन उपादानं विना स्वयं जगत् सृज्येत किल इति चेत् न। उपादानम् आदाय एव जगत् सृजति। तदुक्तं पुष्करे। तेषामेका परायोनिः यद्तेजः परमेश्वरं निमित्तमीश्वरस्तेषाम् उपादानं सुबिन्दुराट्। सूत्रे स्त्रीपुंनपुंसकादित्वात् इति ग्रहणात् स्त्रीपुंनपुंसक संस्थानत्वं प्राप्य प्रतीयमानस्य जगतः कर्ता अस्ति इति ल्यफ्लोपे पञ्चमी। अथवा अर्थप्रपञ्च इव शब्दप्रपञ्चः अपि जगत् कस्यापि कर्ता आदिवक्ता पतिः भवति। सूत्रे कृत्यैतत् सृजत्यस्मादिति उक्तत्वात् जगदपि नित्यं तदेव जगत् सृजति पालयति संहरति पुनः अस्मादेव सृजति। अत्र सत्यकार्यवादस्य अङ्गीकारः प्रकट्यते। पुनश्च सः कर्ता पतिः कीदृशः इत्युक्ते प्रभुः हरः इति पदद्वयं लभ्यन्ते। प्रभुः नाम प्रभवनशीलः, अप्रेत्यः नाम कस्यापि अधीने हरः। पतिः न भवत् इत्यर्थो गम्यते। अस्य पत्युः परः परमात्मा परब्रह्मरूपः परशिवः इति लाक्षणिकवचनानि। एतादृशस्य बहुविचित्रस्य जगतः सृष्टि स्थिति संहारादिकर्ता पतिः विशिष्टज्ञानवानेव स्यात्। एवञ्च पतिः सर्वज्ञतादिशाकुल्ययुक्तः इति चोच्यते सर्वज्ञानोत्तरे। सर्वज्ञता तृप्तिरनादिबोधः स्वतन्त्रता नित्यमनुक्तशक्तिः अनन्तशक्तिश्च निरामयात्मा विशुद्धदेहस्य शिवत्वमेति। षड्गुणाश्च सर्वज्ञत्वं नित्यतृप्तिमत्वम् अनादिबोधत्वं स्वतन्त्रत्वम् अलुप्तशक्तिमत्वम् अनन्तशक्तिमत्वं। परमेश्वरस्य पञ्चकृत्यानि प्रसिद्धानि। तानि च सृष्टिः स्थितिः संहारः तिरोधानम् अनुग्रहः इति। तत्र प्रथमत्रयं प्रथमसूत्रे प्रदर्श्य अन्तिमद्वयं द्वितीयसूत्रे प्रदर्शयति। करोति संस्कृतिं पुंसाम् आज्ञया समवेदया इति। संस्कृतिम् इत्यनेन तिरोभावः अनुग्रहः इति कृत्यद्वयं गृह्यते। आहत्य पञ्चकृत्यान्यपि स्वतः स्वेच्छारूपेण न करोति। परं पुंसां पशूनां आत्मनां कर्मानुसारं तेषां सृष्ट्यादयः भवन्ति। परमेशस्य पत्युः लय भोग अधिकारावस्थाः सन्ति। तत्र अधिकारावस्थायामेव पञ्चकृत्यानि करोति। तदुक्तं मृगेन्द्रे। शक्तोद्युक्तप्रवृत्तश्च कर्ता त्रिविधरिष्यते। शक्तेः प्रवृत्तिभेदेन भेदस्तस्योपचारतः। परशिवस्य सृष्टिक्रिया कथं भवतीति पश्यामः।
शुद्धेन अभिन्नो भूत्वा सृष्ट्यादि कृत्यानि करोति तच्च कदुक्तं मृगेन्द्रे शुद्धे ध्वनि शिवः कर्ता प्रोक्तोऽनन्तोऽसिते प्रभुः बिन्दुं शक्त्या पुराक्षोभ्य शुद्धाध्वानं शिवो सृजत् मायां विद्येशमार्गेण तत्त्वाद्यं चासृजत् पुनः वामादिशक्तिभिर्युक्ता शिवेच्छा विधिचोदितः विद्याराजादिराजेषु मायां विक्षोभ्य मन्त्रणात् इत्येवम् उक्तप्रकारेण शिवः स्वस्मिन् समवेतया अभिन्नरूपेण विद्यमानया शक्त्या आज्ञा नाम्या सहितः शुद्धाध्वनि शुद्धभुवनेषु साक्षात् सृष्ट्यादिकं करोति मिश्रभुवनेषु अशुद्धभुवनेषु च अनन्तादि विद्येशत्वाः सृष्ट्यादिकं करोति पशूनां कर्मानुगुणं तनुकरण भोगादिकं दत्त्वा तस्य मनपरिपाकानन्तरं गुरुरूपेण आगत्य दीक्षां कृत्वा सायुज्यरूपमुक्तिम् अनुगृह्णाति इत्येवं शिवज्ञानबोधपरिचयः तत्रस्थप्रतिपदार्थनिरूपणं च लेशतः मया बालेन प्रस्तुतमत्र भवतां समक्षम् संगोष्ठ्यामस्यां शिवज्ञानबोधशीर्षके भाषितुं तथा च पत्रं समर्पयितुम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः मम हार्दिकान् नमस्कारान् निवेद्य विरमामि। मुख्यातिथीनां भाषणम् एते महान्तः भद्रपुरी संस्कृतकलाशालायां साहित्यविभागे प्राध्यापकाः विराजन्ते एतेषाम् अध्ययनं तावत् साक्षात् काव्यपाठनेन वा अथवा यस्य कस्यापि ग्रन्थस्य अध्यापने तावत् तद्विषयं साक्षात् वयम् अनुभवामः तादृशवैशिष्ट्यं तेषां पाठने वर्तते अतः एतादृशकीर्तियुक्ताः विराजन्ते तत्र उमापतिमहाभागाः एते प्रार्थ्यन्ते वचोभिः अस्मान् सर्वान् अलङ्कुर्वन्तु। प्रथमं मम मह्यम् इमम् अवकाशं दत्तवते सुहृदे शिष्याय च सुब्रह्मण्याय च मम कृतज्ञतां निवेदयामि। इत्यपि आयोजकाः सन्ति अनेके वर्तन्ते परन्तु मम अत्र आदेशः अत्र
विषयः वस्तुगत्या अस्माभिः आलङ्कारिकैः किञ्चित् प्रयत्नः क्रियते नाम शास्त्रमध्ये अस्माकं प्रवेशो भवतु इति यतः शास्त्रम् इत्युक्ते तस्य किञ्चित् लक्षणं भवति अतः तादृशम् अस्माकमपि भवतु इति कृत्वा जगन्नाथादिपण्डितैः शास्त्ररीत्या विषयप्रतिपादनं क्रियते इत्यपि विषयः एक एव रसः अथवा अलङ्कारः ध्वनिः इत्यादयः परन्तु शास्त्रशैल्या यदि निरूपणं क्रियते तर्हि शास्त्रसमावेशः भवेत् शास्त्रान्तर्गतत्वेन तस्यापि गणनं भवेत् इति प्रयत्नः क्रियते तद्वत् अत्रापि एतैः महद्भिः ये विषयाः उक्ताः तेषां तथा बोधनं शिवज्ञानबोधसूत्रनिरूपणेन एतैः आचार्यैः विवेकभट्टमहोदयैः कृतः वर्तते तत्र तथा अस्ति वेदान्तशास्त्रे सामान्यतया अत्र वस्तुगत्या मम तदेव मया आरम्भे उक्तमासीत् अस्मिन् सदसि मम योग्यता कापि नास्ति एव अतः अत्र ये विषयाः प्रतिपादिताः ते विषयाः मत्पक्षतः अतीव नूतनाः विषयाः अतः अस्माभिः वेदान्तिभिः अनेके विषयाः अत्र वस्तुगत्या वेदान्ते अपि वेदान्तशब्देन अस्माभिः रूढ्या अद्वैतवेदान्तः स्वीक्रियते यतः शिवाद्वैते यदि भेदः अस्ति तद् विशिष्टाद्वैते अथवा द्वैतिनां वेदान्ते तावत् भेदः तु अङ्गीक्रियते एव परन्तु अत्र वेदान्तं मतनिरासः इत्युक्ते शुद्ध अद्वैतवेदान्तिनां मतम् इति ज्ञायते एवमेव एतेषां तत्र कथने अपि अनेके विषयाः ज्ञातव्याः पृष्टव्याः आसन् परन्तु इयं संगोष्ठी तादृशी नास्ति इति पूर्वमेव अस्माकं आयोजकैः कथिता वर्तते अतः अनेके विषयाः ज्ञातव्याः नूतनाः विषयाः अस्मिन् शास्त्रे शैवसिद्धान्ते नैके विषयाः वर्तन्ते यद्यपि तेषां तत्र भाषणसमये कश्चन विषयः अनुमानप्रत्ययया सिद्धान्तः कृतः अनुमानप्रत्ययया सिद्धान्तः क्रियते तत्र सावयवत्वात् सकर्तृत्वम् अस्ति इति यतः कर्ता तस्मिन् स्यात् परन्तु स च कर्ता निमित्तरूपेण वर्तते इति सिद्धान्तः उक्तः अस्माकं पक्षे तावत् उपादानमपि निमित्तमपि ब्रह्मैव भवति इति परन्तु अत्र तु विरोधः दृश्यते निमित्तं तावत् भगवान् मम परमेश्वरः सदाशिवः पतिः इति यः उच्यते सः परन्तु उपादानरूपेण माया अथवा बिन्दुः इति स्वीक्रियते इति परन्तु एतत् ज्ञातुमपि अस्माकं नाम अस्माकम् इत्युक्ते वेदान्तैः यः नयः यः क्रमः स्वीकृतः मनननिध्यासनादिविषयाः एवं तत्र सद्विवेचनं सत् नाम किम् असत् नाम किम् एवमेव अनेके विषयाः अस्यापि साक्षात् भगवता सर्वस्यापि विषयस्य सङ्ग्रहरूपेण कथम् अपेक्षते अतः यतोपि ग्रन्थः भवतु संक्षेपरामायणं संक्षेपभारतम् इदानीं संक्षेपसुन्दरकाण्डं तर्हि सहस्रनामस्यापि संक्षेपरूपेण एकेनैव पद्येन वक्तुं शिवं प्रार्थितवती पार्वती इति उच्यते तद्वत् अत्र 12 सूत्रेषु सर्वेपि विषयाः सङ्ग्रहरूपेण सर्वदा भवेयुः इति खलु हृदये प्रोक्ताः इति तर्हि एषा भगवतापि तथा उपदिष्टः अयं ग्रन्थः तादृशशिवज्ञान नाम तत्रापि विचारः अस्ति शिवस्य ज्ञानं वा शिवविषयकज्ञानं वा एवं तत्र वेदान्तपद्धत्या शास्त्रपद्धत्या विचारं प्रस्तूय तत्रैव समापनं कृतवन्तः एते आचार्याः विवेकभट्टः तेभ्यः अपि सभापतिपक्षतः कार्तव्यं मम धन्यवादं निवेदयामि अभिनन्दनामि एवं वेदान्तविद्वद्वरेण्यानां स्थितिगत्या पुरतः विद्यमानाः समीपे विद्यमानाः सर्वेपि मम ज्येष्ठाः वयसा तपसा एवं विद्यया च तेषां पुरतः अहमपि अत्र भागं ममापि भागं भवतु इति अत्र माम् आहूतवद्भ्यः सर्वेभ्यः एवं विशिष्य सुब्रह्मण्यशर्मभ्यः मम कार्तव्यं निवेद्य अहं विरमामि अत्र श्रोतृपक्षः पतिः अलङ्कारशास्त्रे पतिः कथं वर्णितः आलङ्कारिकैः पतिः कथं स्वीकृतः इति वक्तुम् इच्छामि पतिशब्दः रूढ्याबुद्धिः परमेश्वरे प्रयुज्यते अस्माकं पक्षे तावत् पतिः नायकः सामान्यतया शास्त्रे तावत् यतः इदं शास्त्रं शास्त्रस्य अस्य लक्ष्यं तावत् रसानुभवः इति स्वीक्रियते अतः तत्र यद्यपि सामान्यप्रयोजनानि उच्यन्ते
विषयं वर्तते तस्यापि किञ्चित् काव्यस्यापि शास्त्रान्तर्गतत्वेन स्वीकृत्य साहित्यशास्त्रस्य विषये यदि पश्यामः नाम काव्यानि पञ्चमहाकाव्यानि तत्रापि महाकविः वर्तते कालिदासः। कालिदासस्तु परमभक्तः शिवभक्तः इति सर्वप्रसिद्धः। अमुं श्लोकं कोऽपि न जानाति इति न भवति। नाम जगदस्मिन्नलो वन्दे पार्वती परमेश्वरौ। तर्हि तादृशपद्येन पार्वती परमेश्वररूपेण विद्यमानः भगवान् पतिः इति उच्यते। परन्तु तत्र पार्वती परमेश्वरोऽपि शक्त्या समन्वितः पतिः स्वीकृतः। अन्यत्र शाकुन्तले तावत् तस्य अष्टविधमूर्तिः वर्ण्यते। तथा च या षट्सप्तराज्ञा इति पञ्चभूतात्मकत्वेन चन्द्रसूर्यरूपेण एवं विजयमानस्वरूपेण च भगवान् परमेश्वरः अष्टमूर्त्या सर्वं करोति इति। विक्रमोर्वशीये तावत् नाम यतः कालिदासेन कश्चन विषयः उच्यते चेत् सर्वकविना सम्मतः भवेत्। अतः कालिदाससम्मतम् अत्र अहं निवेदयितुम् इच्छामि। विक्रमोर्वशीये कालिदासेन एवं वर्ण्यते तत्र मङ्गलपद्ये। यतः काव्ये तावत् अन्यः विषयः स्यात् तत्तु प्रकृतानुगुणेन भवेत्। यद्यपि कुमारसम्भवे तत्र तथा प्रस्तुतिः वर्तते। अष्टषष्ठे सर्गे सप्तऋषीणां तत्र स्तोत्रं वर्तते, एवं देवानां स्तुतिः वर्तते। तादृशस्तरे तावत् प्रकृतानुगुणेन भवेत्। परन्तु कालिदासीयं मतं किम् इति ज्ञातव्यं चेत् तत्र मङ्गलपद्ये परमेश्वरस्य तथा स्तुतिः क्रियते। वेदान्तेषु यमापदेकपुरुषं व्याप्यस्थितं रोदसी यस्मिन् ईश्वर इत्यगण्यविषयः शब्दः यथार्थाक्षरः अन्तर्यश्च मूर्च्छुभिः नियमितप्राणादिविर्विद्यते संस्थानुः चिरभक्तियोगसुलभः विशेषायास्तुवः। तर्हि अत्र भवतां प्रश्नस्य सर्वस्यापि उत्तरम् आगतं स्यात्। अनेन पद्येन भगवान् परमेश्वरः कीदृशः आलङ्कारिकैः स्वीक्रियते इति ज्ञायते। नाम इदानीं शिवबोधज्ञानसूत्रे यः परमेश्वरः उक्तः तादृशः एव अत्र परमेश्वरः निरूप्यते। नाम वेदान्तेषु यमाहुः एकपुरुषं व्याप्यस्थितं रोदसी। प्रातः अत्र सौरीशमहोदयः मन्ये तदा अत्र स्थितमासीत्। तर्हि तदा स्वभावनिर्मल तत्र दृक्क्रियारक्षणशक्तिमत्वम् इति यदा उक्तं तत्र व्यापकः सः भगवान्। तर्हि व्याप्यस्थितं रोदसी। यः व्यापकः सः कः इति अग्रिमे पद्ये उच्यते। तथा च वेदान्तेषु यमाहुः वेदान्तेषु इति बहुवचनेन न केवलम् एकस्याम् उपनिषदि सर्वासु उपनिषत्सु। अतः तत्र काश्चन उपनिषदः एतादृशपद्धत्याः भवन्ति इत्यादिकं मास्तु। सर्वासु उपनिषत्सु यः एकपुरुषः उक्तः सः एव व्याप्यस्थितं रोदसी। सः परमेश्वरः। यस्मिन् ईश्वरः सः कः इति अग्रिमपादे उच्यते। यस्मिन् ईश्वरः इत्यनन्यविषयः शब्दः। तर्हि ईश्वरः इत्युक्ते स एव परमेश्वरः एव ईश्वरः। ईश्वरशब्दस्य अत्र व्युत्पत्तिः अपि उच्यते यथार्थाक्षरः। ईश्वरः युष्टे इति युष्टे इति ईश्वरः। अथवा अश्नोदिति धातोः तत्रापि भवति। अश्नोदिति धातोः कश्चन उनादिप्रत्ययः तेन ईश्वरः इति अश्नोति इति शब्दस्य अर्थः क्रियते व्याप्नोति। तर्हि व्यापकः सर्वव्यापी वर्तते। तत्र ईश्वरशब्दस्य व्युत्पत्तिः यदा वैयाकरणः यन्तः अत्र ईशधातोः तत्र ईश स्थेश इति सूत्रमस्ति। स्थेशभास विषकसः परस्य इति कश्चन किञ्चित् सूत्रं। तर्हि ईशधातोः स्थेश इति सूत्रस्य आरम्भः। स्थाधातोः उपरि वरच्प्रत्ययः स्थावरम् भवति। तर्हि ईशधातोः उपरि वरच्प्रत्ययेन ईश्वरः इति। एवं ईश्वरायः उक्तः सः एव ईश्वरशब्दः अनन्यविषयः वर्तते। सः एव अत्र परमेश्वरः अस्माकं
भाषणार्थम् आगच्छति। गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। अन्यदपि शीर्षकं दत्तं वर्तते मया। शैवागमस्य सर्वशास्त्रोपकारकत्वम् इति शीर्षकं दत्तम् आसीत्, परन्तु तस्मिन् शीर्षके तावत् मुरळिः इति अत्र कार्यं कुर्वन् अस्ति, सः भाषितुं प्रवृत्तः, परन्तु तैः नैव आगतः इत्यस्मात् तैः साकं शीर्षकमपि गतं वर्तते। अतः इदमपि अवश्यं सर्वैरपि ज्ञातव्यम्। इतः पूर्वं ये विषयाः प्रोक्ताः सन्ति ते सर्वे विषयाः सिद्धान्तशैवागमेषु वर्तन्ते। विद्यमानविषयाणां प्रस्तुतिः एव समीचीनतया तैः कृता वर्तते, परन्तु सिद्धान्तशैवागमस्य सर्वशास्त्रोपकारकत्वं कथं, मीमांसाशास्त्रस्य उपकारकत्वं कथं, न्यायशास्त्रस्य सर्व उपकारकत्वं कथं, वेदान्तशास्त्रस्य उपकारकत्वं कथम् इति एतैः अध्यक्षपादैः उच्यते उक्तः वर्तते। शुद्ध अद्वैतवेदान्ते तावत् ईश्वरः निमित्तभूतः इति वर्तते, परन्तु श्रीकण्ठभाष्येपि प्रकृत्यधिकरणे परमेश्वरस्य निमित्तकारणत्वमपि सम्भवति, उपादानकारणत्वमपि सम्भवति इति श्रीकण्ठ आचार्यैः सम्यक् प्रतिपादितं वर्तते। प्रकृत्यधिकरणम् इत्यस्मिन् अधिकरणे प्रकृत्यधिकरणे परमेश्वरः निमित्तकारणः अपि भवति, उपादानकारणः अपि परमेश्वरः भवति इति वर्तते, परन्तु एतेषां सविधे एव वक्तुम् अतीव इच्छा वर्तते मनसि, अत एव अहं वदन् अस्मि, चिन्ता मास्तु। एकमेव वैयाकरणः इति सूत्रमपि एतैः उक्तं वर्तते। मोक्षविषये तावत् वेदान्तमत मोक्षः कथं निरस्तः शैवदृष्ट्या इत्युक्ते युष्माभिः अद्वैतभावना एव ये ब्रह्मैव सत्यं जगन्मिथ्या इति एकमेव द्वितीयम् इति उच्यते। यदि मोक्षसाधनं कथं क्रियते, साधनेन एव किल मोक्षः साध्यते। यदि साधनमिति अन्यत् स्वीक्रियते तर्हि एकत्वं विहन्यते किल। मम माता बन्ध्या इतिवत् भवति इति भवति उदाहरणमिति हास्यतया निरस्यते, तदेव वेदान्तशास्त्रस्य उदाहरणम् इति सूत्रमिति उच्यते। एकमेव उक्त्वा अहं विरमामि, अन्यसत्रस्य अवकाशः विधीयते। सिद्धान्तशैवागमः व्याकरणशास्त्रस्य कृते कथम् उपकुरुते इत्यत्र तद्धितान्तर्गत स्वार्थिकप्रकरणम् इति कञ्चन प्रकरणं वर्तते। तस्मिन् प्रकरणे बहवः प्रत्ययाः विहिताः सन्ति। तत्र कश्चन प्रत्ययः भवति कन् इति प्रत्ययः। कन् इति कश्चन प्रत्ययः। इवे प्रतिकृतौ इति सूत्रं वर्तते। अनेन सूत्रेण कन् प्रत्ययः विहितः। कस्मिन् अर्थे इत्युक्ते सदृशे द्योत्ये अयं प्रत्ययः विहितः। उदाहरणार्थम् अश्वप्रतिकृतिं वयं स्वीकुर्मः। स्वीकृत अश्वप्रतिकृतिं कथम् आह्वयामः इत्युक्ते अश्वकः इत्येव आह्वयामः। कथम् इत्युक्ते अश्वसदृशः वर्तते इयं प्रतिकृतिः, अतः अश्वकः। प्रकृत्यर्थे द्योत्ये अयं प्रत्ययः कन् इति कश्चन प्रत्ययः विहितः। सदृशाद्य द्योत्ये सदृशत्वं वर्तेते कन् प्रत्ययः। कश्चन भिक्षाटनार्थं स्वामिनां प्रतिकृतिं हस्ते स्वीकृत्य भिक्षार्थम् अटन्ति। तत्र कश्चन प्रश्नः आगतः। तत्र चित्रपटे चित्रकः अथवा शिवकः विष्णुकः इत्यपि वक्तुं पार्यते वा इति। यदि सदृशः एव किल वर्तते, तत्र अन्यत् सूत्रं देवपथादिभ्यश्च इति सूत्रं वर्तते।
तस्मिन् गणे पाठात् प्रथमं कन् प्रत्ययस्य प्रसक्तिः तदनन्तरं देवपथादिभ्यश्च इत्यस्मिन् गणे पाठात् प्राप्त कन् प्रत्ययस्य निषेधः देवपथादिभ्यश्च इत्यनेन सूत्रेण क्रियते तत्र शैव तत्र नागेश भट्टाचार्यैः सम्यक् कश्चन सिद्धान्त शैवागम तत्त्वं प्रतिपादितं वर्तते नागे सिद्धान्त शैवागमे तावत् त्रयं मुख्यं भवति मंत्रं क्रिया भावना इति भावना अत्यन्त मुख्यतमा भवति अत एव आवाहन समये तत्र वयं वदामः लिंगाकार उपमर्देन भावने लिंगदां त्यजेत् कुंभ आकार उपमर्दने कुंभदां त्यजेत् यदि कुंभे तावत् ईश्वर भावना नैव आगच्छेत् इत्युक्ते कुंभे तावत् शिवः नैव आराधनीयः त्वया त्यज्यत इति भावना स्थापयति अत्र तत्र भवान् नागेशभट्टः सम्यक् वर्णयति स्म देवपथादिभ्यः यदि गणपाठस्य प्रसक्तिः एव मास्तु इति यतः इवे प्रतिकृतो यदि सूत्रस्यापि प्रसक्तिः मास्तु यतः कश्चन दीक्षां प्राप्य स्वगृहे तावत् लिंगे तावत् शिवपूजां कुर्वन् अस्ति तस्य बुद्धिः कीदृशी भवति इत्युक्ते यः कैलासे ईश्वरः यः भवेत् स एव परमेश्वरः अस्मिन् मम लिंगे भवति तं परमेश्वरमेव अहम् आराधयामि इति सदृश भेद भावना तस्य नैव भवेत् अतः यत्र सदृश बुद्धिः भवति तत्रैव कण्प्रत्ययस्य अवकाशः तन्निषेधनाय देवपथादिभ्यश्च गणपाठेन निषेधः परन्तु अस्माकं तावत् या भावना वर्तते सा सैव भावना एव अत्र वर्तते अतः सदृश बुद्धिः नास्ति अतः कण्प्रत्ययस्यापि प्रसक्तिः नास्ति इति सिद्धान्त शैवागम तत्त्वं द्योतयन्ति तत्र भवन्तः नागेशभट्टाः अतः सिद्धान्त शैवागमः व्याकरणशास्त्रस्यापि उपकारकः भवति इति मम अभिप्रायः भवतु नाम स्वीकृतसमयस्य क्षम्यताम् तदनन्तरम् इदानीं चतुर्थसत्रम् आरभ्यते चतुर्थसत्रं तावत् केन नाम्ना भवति इत्युक्ते कडलूरु सम्बन्धशिवाचार्य नाम्ना एतत् सत्रं प्रारभ्यते अस्य सत्रस्य मुख्यातिथयः विराजन्ते तत्र भवन्तः आगमकल्पद्रुमाः मम आचार्याणां गुरवः एते एतान् सम्प्रार्थयामि मञ्चं अलङ्कुर्वन्तु इति तदनन्तरं मुख्यातिथिरूपेण एते विराजन्ते सर्वेश्वरशिवाचार्याः प्रांशुपालाः श्रीमद् श्रीकण्ठ विद्याशालायाः एते प्रांशुपालाः विराजन्ते अतः तान् अहं सम्प्रार्थयामि मञ्चं अलङ्कुर्वन्तु इति अस्मिन् सत्रे तावत् सिद्धान्तशैवशास्त्रस्य जीवनोन्नतिम् अवलम्ब्य भाषितुं प्रवृत्ताः मम सहपाठिनः गणेशशिवाचार्याः इमे साहित्य आलङ्कारिकाः मधुरैतः तदनन्तरं सिद्धान्तशैवशास्त्रे दीक्षा इति अस्मिन् शीर्षके भाषितुं आयान्ति श्री योगेश्वर शिवः BA वैयाकरणः सोऽपि वैयाकरणः तिरुपतितः सोऽयं तिरुपति आचार्याणां पुत्रः एव सिद्धान्तशैवशास्त्रे षडध्वा इत्यं शीर्षकम् अवलम्ब्य भाषितुम् इच्छुकः भवति गौरीशङ्करशिवाचार्यः